ॐ श्री दुर्गायै नमः। श्री दुर्गाष्टोत्तर सतनाम अष्टोत्तर ईश्वरवाच सतनाम प्रवक्ष्यामि श्रीनिस कमलानेन यस्प्रसाद मात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भाव प्रीता भाविनी भवमोचिनी आर्या दुर्गा जया जाद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चन्द्रघण्टा महातपा मनोबुद्धिरहङ्कार चित्तरूपा जिताजिति सर्वमन्त्रमयी सत्या सत्यानन्द स्वरूपिणी अनन्ता भावनी भाव्या भाव्या सदा गतिः। शाम्भवी देवमाता च चिन्तारत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अर्पणार्केन पाटली पाटली पति पाटाम्बरी परिधाना कमलजीरञ्जनी अमेय विक्रमा कूडा सुन्दरी सुरसुन्दरी वनदुर्गा च मातङ्गी मातङ्गी मुनि पूजिता ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुण्डा च वाराही लक्ष्मी स्वप्रसाकृति विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुधिधा बहुला बहुल प्रेम सर्ववाहन वाहना शुम्भ निशुम्भहनिनी महिषासुरमर्दिनी मधुकैटभहन्त्रिणी च चण्डमुण्डविनाशिनी सर्वासुरविनाशिनी च सर्वदानवधात्नी सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेकास्त्रहस्ता च अनेकास्त्रधारिणी कुमारी च कन्या च कैशोरी अप्ति अपौढ़ा च पौढ़ा च वृद्धमाता फलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्र्यस्तस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूते कराली च अनंता परमेश्वरी कात्यायनी च सर्वि च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं प्रभे नित्यं दुर्गाणां ताष्टकं नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती धनं धान्यं सुतं जायां हयं हस्तिनेव च चतुर्वर्गे था चान्ते लब्धेन च शाश्वतीम्। कुमारी पूज्येता तु धार्यत्वदेवी सुरेश्वरी पूज्येत पर्या भक्त्या पठेन्यां ताष्टकं तस्सित पर्वे देवी देवी सर्वे राजनोतास्तं यान्ति राशिमाप्तात् गौरोचनाल्कुप्रेण सिन्दूरकर्पूरेण विलिख्या सिन्दूरकर्पूरमधुत्रेण विलिख्या यन्त्रं विधिना विधिज्ञो भवेष्यत।